एकोनपञ्चाशत् सर्गः सीतापहरणम् सीताया वचनं श्रुत्वा दशग्रीव प्रतापवान् हस्ते हस्तं समाहत्य चकार सुमहत्वपुः समैथिलीं पुनर्वाक्यं बभाषे वाक्यकोविदः नोन्मत्तया श्रुतौ मन्ये मम वीर्यपराक्रमो उद्वहेयं भुजाभ्यां तु मेदिनीमम्बरे स्थितः आपिबेयं समुद्रं च हन्यां मृत्युं रणे स्थितः अर्कं रुन्ध्यां शरैस्तीक्ष्णैः निर्भिन्ध्यां हि महीतलं कामरूपिणमुन्मत्ते पश्य मां कामदम्पतिम् एवमुक्तवतस्तस्य रावणस्य शिखिप्रभे वृद्धस्य हरिपर्यन्ते रक्ते नेत्रे बभूवतुः सद्य सौम्यं परित्यज्य भिक्षुरूपं स रावणः स्वं रूपं कालरूपाभं भेजे वैश्रवणानुजः संरक्तनयन श्रीमान् तप्त काञ्चन भूषणः क्रोधेन महताविष्टः नीलजीमूत सन्निभः दशास्यो विंशति भुजः बभूवक्षणदाचरः सपरिव्राज गच्छद्म महाकायो विहाय तत् प्रतिपेदे स्वकं रूपं रावणो राक्षसाधिपः संरक्तनयन क्रोधात् जीमूत निजय प्रभः रक्ताम्बरधरस्तस्थौ स्त्रीरत्नं प्रेक्ष्य मैथिलीं सीतामसितके शान्तां भास्करस्य प्रभामिव वसनाभरणोपेतां मैथिलीं रावणो ब्रवीत् त्रिषु लोकेषु विख्यातं यदि भर्तारमिच्छसि मामाश्रय वरारोहे तवाहं सदृशपतिः मां भजस्व चिराय त्वम् अहं श्लाघ्यपतिस्तव नैव चाहं क्वचिद् भद्रे करिष्ये तव विप्रियं त्यज्यतां मानुषो भावः मयि भावप्रणीयतां राज्याच्युतमसिद्धार्थं रामं परिमितायुषं कैर्गुणैरनुरक्तासि मूढे पण्डितमानिनी यस्त्रिया वचनाद्राज्यं विहाय स सुहृज्जनम् अस्मिन् व्यालानुचरिते वने वसति दुर्मतिः इत्युक्त्वा मैथिलीं वाक्यं प्रियार्हां प्रियवादिनीम् अभिगम्य सुदुष्टात्मा राक्षसकाममोहितः जग्राह रावण सीतां बुधख्ये रोहिणीमिव वामेन सीतां पद्माक्षीं मूर्धजेषु करेण सह पूर्वोस्तु दक्षिणेनैव परिजग्राहपाणिना तं दृष्ट्वा मृत्युसङ्काशं तीक्ष्णदंष्ट्रं महाभुजं प्राद्रवन् गिरिसङ्काशं भयार्थावनदेवताः स च मायामयो दिव्यः खरयुक्तः खरस्वनः प्रत्यदृश्यत हेमाङ्गः रावणस्य महारथः ततस्तां परुषैर्वाक्यैः भत्सयन् स महास्वनः अङ्केनादाय वैदेहीं रथमारोपयत्तदा सा गृहीता विचुक्रोश रावणेन यशस्विनी रामेति सीता दुःखार्ता
ramam duragatam vane tamakamamsakamarthaga pannagendra vadhumiva viveshtamanamadaya utpapatatha ravanaga tatasarakshasendrena hriyamana vihayasa bhrisham chukroshamatteva भ्रांतचित्ताय थातुरा हा लक्ष्मण महाभागो गुरुचित्त प्रसादक ह्रियमाणं न जानीषे रक्षसा मामर्षिणा जीवितं सुखमर्थांश्च धर्महेतो परित्यजन् ह्रियमाणम धर्मेण मां राघव न पश्यसि ननु नाम विनीतानां विनेतासि परन्तप कथमेवं विधं पापं न त्वं शाधि रावणं न तु सद्यो विनीतस्य दृश्यते कर्मण फलं कालोऽप्यङ्गी भवत्यत्र सस्यानामिव पत्तये सकर्म कृतवानेतत् कालोपहत चेतनः जीवितान्तकरं घोरं रामाद्व्यसनमाप्नुहि हन्तेदानीं सकामास्तु कैकेयी सह बान्धवैः ह्रिये यद्धर्मकामस्य धर्मपत्नी यशस्विनः आमन्त्रये जनस्थाने कर्णिकारान् सुपुष्पितान् क्षिप्रं रामायशं सध्वं सीतां हरति रावणः माल्यवन्तं शिखरिणं वन्दे प्रस्रवणं गिरिं क्षिप्रं रामायशं सत्वं सीतां हरति रावणः हंसकारण्डवाकीर्णां वन्दे गोदावरीं नदीम् क्षिप्रं रामायशं सत्वं सीतां हरति रावणः दैवतानि च यान्यस्मिन् वने विविधपादपे नमस्करोम्यहं तेभ्यः भर्तुशंसतमां हृतां यानि कानिचिदप्यत्र सत्त्वानि निवसन्त्युत सर्वाणि शरणं यामि मृगपक्षिगणानपि प्रियमाणां प्रियां भर्तुः प्राणेभ्योऽपि गरीयसीं विवशापहृता सीता रावणेनेति शंसत विदित्वा मां महाबाहुः अमुत्रापि महाबलः आनेष्यति पराक्रम्य वैवस्वतहृतामपि सा तदा करुणावाचः विलपन्ति सुदुःखिता वनस्पतिगतं गृध्रं ददर्शायतलोचना सातमुद्वीक्ष्य सुश्रोणी रावणस्य वशं गता समाक्रन्दद्भयपरा दुःखोपहतया गिरा जटायोपश्यमामार्य ह्रियमाणामनाथवत् अनेन राक्षसेन्द्रेण करुणं पापकर्मणा नैष वारयितुं शक्यः तव क्रूरो निशाचरः सत्त्ववाञ्छितकाशी च सायुधश्चैव दुर्मतिः रामाय तु यथा तत्त्वम् जटायो हरणं मम लक्ष्मणाय च तत्सर्वम् आख्यातव्यमशेषतः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां अरण्यकाण्डे सीतापहरणं नाम एकोनपञ्चाशत् सर्गः।